ॐ श्रीमल्सिंहासनेश्वर्यै नमः। ॐ चिदग्निकुण्डसम्भूतायै नमः। ॐ देवकार्यसमुद्यतायै नमः। ॐ उद्यद्भानुसहस्राभायै नमः। ॐ चतुर्बाहुसमन्वितायै नमः। ॐ रागस्वरूपपाषाढ्यायै नमः। ॐ क्रोधाकाराङ्कुशोज्ज्वलायै नमः। ॐ मनोरूपेक्षुकोदण्डायै नमः। ॐ पञ्चतन्मात्रसायकायै नमः। ॐ निजारुणप्रभापूरमज्जल्ब्रह्माण्डमण्डलायै नमः। ॐ चम्बकाशोकपुन्नागसौगन्धिकलसल्कजायै नमः। ॐ कुरुविन्दमणिश्रेणी कनल्कोडीरमण्डितायै नमः। ॐ अष्टमीचन्द्रविभ्राजदलिगस्थलशोभितायै नमः। ॐ मुखचन्द्रकलङ्गाभमृगनाभिविशेषकायै नमः। ॐ वदनस्मरमाङ्गल्यगृहतोरणचिल्लिकायै नमः। ॐ वक्त्रलक्ष्मीपरीवाह चलन्मीनाभलोचन।